श्री हनुमद अष्टाविंशतिनाम स्तोत्रम्। ब्रह्मोवाच ओम हनुमान अंजनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षहंता रामसखा रामकार्यधुरंधरः महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनोजितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्यकृतजपतांवरः शिवध्यानपरो नित्यं शिवपूजापरायणः। ब्रह्मोवाच ओम हनुमान अंजनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षहंता रामसखा रामकार्यधुरंधरः महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनोजितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्यकृतजपतांवरः शिवध्यानपरो नित्यं शिवपूजापरायणः। ब्रह्मोवाच ओम हनुमान अंजनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षहंता रामसखा रामकार्यधुरंधरः महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनोजितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्यकृतजपतांवरः शिवध्यानपरो नित्यं शिवपूजापरायणः। ब्रह्मोवाच ओम हनुमान अंजनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षहंता रामसखा रामकार्यधुरंधरः महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनोजितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्यकृतजपतांवरः शिवध्यानपरो नित्यं शिवपूजापरायणः। ब्रह्मोवाच ओम हनुमान अंजनासूनुः वायुपुत्रो महाबलः
कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षहन्ता रामसखा रामकार्यधुरन्धरः महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनोजितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्यकृतजपताम्बरः शिवध्यानपरो नित्यं शिवपूजापरायणः ब्रह्मोवाच ॐ हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षहन्ता रामसखा रामकार्यधुरन्धरः महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनोजितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्यकृतजपताम्बरः शिवध्यानपरो नित्यं शिवपूजापरायणः ब्रह्मोवाच ॐ हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षहन्ता रामसखा रामकार्यधुरन्धरः महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनोजितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्यकृतजपताम्बरः शिवध्यानपरो नित्यं शिवपूजापरायणः ब्रह्मोवाच ॐ हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षहन्ता रामसखा रामकार्यधुरन्धरः महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनोजितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्यकृतजपताम्बरः शिवध्यानपरो नित्यं शिवपूजापरायणः ब्रह्मोवाच ॐ हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षहन्ता रामसखा
रामकार्यधुरन्धरः महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनोजितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्यकृतजपताम्बरः शिवध्यानपरो नित्यं शिवपूजापरायणः ब्रह्मोवाच ॐ हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरसीताशोकविनाशकः अक्षहन्ता रामसखा रामकार्यधुरन्धरः महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनोजितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्यकृतजपताम्बरः शिवध्यानपरो नित्यं शिवपूजापरायणः ब्रह्मोवाच ॐ हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरसीताशोकविनाशकः अक्षहन्ता रामसखा रामकार्यधुरन्धरः महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनोजितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्यकृतजपताम्बरः शिवध्यानपरो नित्यं शिवपूजापरायणः ब्रह्मोवाच ॐ हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरसीताशोकविनाशकः अक्षहन्ता रामसखा रामकार्यधुरन्धरः महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनोजितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्यकृतजपताम्बरः शिवध्यानपरो नित्यं शिवपूजापरायणः ब्रह्मोवाच ॐ हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरसीताशोकविनाशकः अक्षहन्ता रामसखा रामकार्यधुरन्धरः महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः
निरञ्जनोजितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्यकृतजपताम्बरः शिवध्यानपरो नित्यं शिवपूजापरायणः। ब्रह्मोवाच ॐ हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरसीताशोकविनाशकः अक्षहन्ता रामसखा रामकार्यधुरन्धरः महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनोजितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्यकृतजपताम्बरः शिवध्यानपरो नित्यं शिवपूजापरायणः। ब्रह्मोवाच ॐ हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरसीताशोकविनाशकः अक्षहन्ता रामसखा रामकार्यधुरन्धरः महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनोजितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्यकृतजपताम्बरः शिवध्यानपरो नित्यं शिवपूजापरायणः। ब्रह्मोवाच ॐ हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरसीताशोकविनाशकः अक्षहन्ता रामसखा रामकार्यधुरन्धरः महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनोजितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्यकृतजपताम्बरः शिवध्यानपरो नित्यं शिवपूजापरायणः। ब्रह्मोवाच ॐ हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरसीताशोकविनाशकः अक्षहन्ता रामसखा रामकार्यधुरन्धरः महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनोजितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता
भाष्यकृतजपतांवरः शिवध्यानपरो नित्यं शिवपूजापरायणः। ब्रह्मोवाच ॐ हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षहन्ता रामसखा रामकार्यधुरन्धरः महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनोजितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्यकृतजपतांवरः शिवध्यानपरो नित्यं शिवपूजापरायणः। ब्रह्मोवाच ॐ हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षहन्ता रामसखा रामकार्यधुरन्धरः महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनोजितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्यकृतजपतांवरः शिवध्यानपरो नित्यं शिवपूजापरायणः। ब्रह्मोवाच ॐ हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षहन्ता रामसखा रामकार्यधुरन्धरः महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनोजितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्यकृतजपतांवरः शिवध्यानपरो नित्यं शिवपूजापरायणः। ब्रह्मोवाच ॐ हनुमान् अञ्जनासूनुः वायुपुत्रो महाबलः कपीन्द्रो पिङ्गलाक्षश्च लङ्काद्वीपभयङ्करः प्रभञ्जनसुतो वीरस् सीताशोकविनाशकः अक्षहन्ता रामसखा रामकार्यधुरन्धरः महौषधगिरिर्हारी वानरप्राणदायकः वागीशतारकश्चैव मैनाकगिरिभञ्जनः निरञ्जनोजितक्रोधो कदलीवनसंवृतः ऊर्ध्वरेता महासत्त्वा सर्वमन्त्रप्रवर्तकः महालिङ्गप्रतिष्ठाता भाष्यकृतजपतांवरः शिवध्यानपरो नित्यं शिवपूजापरायणः। इति श्री हनुमदष्टाविंशतिनाम स्तोत्रम् श्री हनुमतार्पणमस्तु।
ॐ श्री हनुमद्देवाय नमः।